सीता समारोपितवामभागम् पाणो महासायविचारुजापम् नमामि रमृधवंशनाथम् आरो रामतपोवनादिगमनम् हत्वा मृगां कञ्चनं वैदेहरणं जटाय मरणं सुग्रीवसम्भाषण बाले निर्दलनं समूद्रतरणं लङ्कापुरी दौहनं पश्चात् एतद्धि रामायणम् ॐ अस्य श्रीरामरक्षस्तोत्रमन्त्रस्य बुधकौशिकरिषिः श्रीसीतारामचन्द्रो देवता अनुष्टुच्छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकम् श्रीरामचन्द्रप्रीत्यर्थे रामरक्षस्तुत्र विनियोगः ध्यायदानुवाहं धृतशधनुसम्बद्धपद्मासनस्थं पीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नम् ीतामुखकमलमिरल्लोजनं निरदाभम् नानालङ्कारदितं दधत मुरुजटामण्डलं रामचन्द्रम् चरितां रघुनाथस्य सत्कोटिप्रविस्तरम् एकैकमक्षरं एक पुंसाम् महापातकनाशनम् ध्यात्पानिलोत्पदश्यामम् रामाम्रजीवलोचनम् जानकी लक्ष्मणोपेतम् जटामकुटमण्डितम् षितोनुर्वाण पाणिं नक्तां चरान्तकं स्वलीलया जगत्रातुमाविर्भूतमजं विभुम् प्राज्ञः पापग्निं सर्वकामदाम् शिरोमि राघवः पातु भाराम दशरथात्मज है, भोराम दशरथात्मज है, कौशल्ले योद्रिशोपातु, विश्वामित्र प्रिय ग्रहणम् पाव तो मखत्राता, मुखम मित्रवचसल जीवां विद्या निधि पातु कंठां भरत बंधित हैं स्कंदाओं दिव्या युद्ध पातु भुजों वक्षे शकार मुक्त हैं कराओं पातु विद्यां जामेदान्यजे मध्यम पातु खरत नाभिं जाम पातु सत्थिने हनुमत्प्रभुः पुरुरघुत्तमः पातु सेतु कृत्पातु जङ्घे दशमुखान्तपः पादौ विभीषणश्रीलः पातुरमोऽखिलं वपुः एतां रामबलोपेतां रक्षव्यति पठेत् सचिरायो सुखी पुत्री विजयी विनयी भवेत् चारिण सारिणश्चिण न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति राम भद्रेति रामचन्द्रेतिव स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगजयित्रैकमन्त्रेण रामनाभिरक्षितं यः कण्ठे धारयेतस्य तस्य सर्वसिद्धयः भज्रपञ्चरनामे दमयो कवचन स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रक्षामि मां हरः तथा लिखितवान्प्राप्तः प्रबोद्धो बुद्धकौशिकः आरामः क्षाणां विरामः सकलपदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् शनः प्रभुः तरुणोपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविसरसौचीरकृष्णाजिनां वरौ फलमूलासिनो दान्तो तापसौ ब्रह्मचारिणौ पुत्रो दशरथस्यैतो भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठो शर्वधनुष्मतां हृत्सः कुलनिहन्तारो त्रायतां नो रघुत्तमौ

रामोदा शरथीसूरो लक्ष्मणानुचरो बले काकुत्थः पुरुषः पूर्णः कौशल्ययोरघोत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी अप्रमेय श्रीमान्मप्रमेयपराक्रमः इत्येता निजपन् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादश्यामं पद्मापितवाससं स्तुवन्ति नामभिर्तिव्यैर्न ते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकूत्थं करुणार्णवं गुणयतिं विप्रियां धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामम् रघुकुतिलक रावणारीमाद्रा रामचंद्रा वेदसे रघुनाथय सीताय पतए नम श्रीराम राम रघुनंदन राम श्रीराम राम भरताग्रज राम राम श्रीराम राम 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 श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणो मनस स्मरामि श्रीरामचन्द्रचरणौ वचश गृणामि श्रीरामचन्द्रचरण श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखारामचन्द्रः सर्वस्व मे रामचन्द्रो ैव जाने वा जाने, जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकत्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीराम् जीवनेत्रं रघुवंशनाथं करुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततोल्यवेगम् जितेन्द्रियां बुद्धिमतां वरिष्ठम् वातात्मजं वानरयोथ मुख्यं श्रीरामदूतं शरणं शरणां प्रपद्ये कूजन्तं राम रामेति मधुरं मधुरक्षरम् आरुह्य शाखां वन्दे कोकिलम् आपदामपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामम् भूयो भूयो नमाम्यहं भरजनां भवबीजानाम् अर्जनम् सुखसम्पदां तर्जनं यमदूतानां राम रामे, रामे दिवर्जनं रामो राजमणि सदा विजयते रामां रमे संभजे रामेणा विहता निशाचरचमो रामाय तस्मै नमः ति परायणं परतरां रामास्य दसोऽस्म्यहं रामे चित्तलय सदा भवतु मे भो राम मामोद्धर रामेति राम रामेति रमे रामे, रामे मनोरमे सहस्राम तत्तुल्या राम नाम वरानने राम रामेति रामेति रमे रामे मनो रमे सहस्रनाम तत्तुल्यं रामनामवने स्वस्ति श्रीबुद्धकौशिकमुनिविरचितं श्रीरामरक्षास्तोत्रं परिपूर्णम् बुधरजा रामचन्द्रभगवान् की हो